श्री महामृत्युंजय कवच श्री गणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युंजयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरीं तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। अथ विनियोगः ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जूं शक्तिः सह कीलकं हौमीति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जूं सः हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रैलोचनोऽवताद्गण्डौ नासाम्ये त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंधरां कालमथनो गलं गणप्रियोऽवतु स्कंधौ स्कंदपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादंगुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शरवः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुलफोपायाज्जटाधारी पादौ मृत्युंजयोऽवतु पादादिमूर्धपर्यन्तं मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युंजयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ओम जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सरमेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ओम जुं सः हौं मृत्युंजयः इतीदं कवचं पुण्यं
त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन् मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युंजय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युंजयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तंत्रे देवी रहस्ये मृत्युंजय कवचं श्रीमहादेवार्पणमस्तु। भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युंजयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरीं तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अथ विनियोगः ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता ओम बीजं जूं शक्तिः सह कीलकं हौमीति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ओम जूं सः हौं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रैलोचनोऽवताद्गण्डौ नासाम्ये त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंधरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शरवः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुलफोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं
वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायाम् दाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सरमेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे देवी रहस्ये मृत्युञ्जय कवचं श्रीमहादेवार्पणमस्तु। भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरीं तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अथ विनियोगः ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः सह कीलकं हौमीति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जय कवच पाठे विनियोगः ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जुं सः हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्छ्रुति त्रैलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो
मुखम बटुक भैरवः कंधरां कालमथनो गलं गणप्रियोऽवतु स्कंधौ स्कंदपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादंगुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वो मे मारशासनः शरवः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवता जानु जंघे में काल भैरवः गुलफोपाया जटाधारी पादौ मृत्युंजयोऽवतु पादादि मूर्ध पर्यन्तं मघोरः पातु मे सदा शिरसः पाद पर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युंजयश्च मां रणे राजकुले द्यूते विषमे प्राण संशये पायात् ओं जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सरमेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युंजय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युंजयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तंत्रे देवी रहस्ये मृत्युंजय कवचं श्रीमहादेवार्पणमस्तु। भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युंजयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरीं तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने
अथ विनियोगः। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः। श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जूं शक्तिः सह कीलकं हौमीति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जूं सः हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्छ्रुति। त्रैलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कंधरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वो मे मारशासनः। शरवः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुलफोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं मघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ईशान्यामीश्वरः पायादाग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सरमेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्परमेश्वरं
प्रशमं याति मृत्युंजय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसंपदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे देवी रहस्ये मृत्युञ्जय कवचं श्रीमहादेवार्पणमस्तु। भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरीं तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अथ विनियोगः ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता ओम बीजं जूं शक्तिः सह कीलकं हौमीति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ओम जूं सः हौं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम हौं भ्रुवौ सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रैलोचनोऽवताद्गण्डौ नासाम्ये त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंधरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वो मे मारशासनः शरवः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुलफोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् दाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः
प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सरमेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे देवी रहस्ये मृत्युञ्जय कवचं श्रीमहादेवार्पणमस्तु। भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरीं तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अथ विनियोगः ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः सह कीलकं हौमीति तत्त्वं चतुर्वर्ग साधने मृत्युञ्जय कवच पाठे विनियोगः ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जुं सः हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रैलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंधरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शरवः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः
जागरूकोऽवता जानु जंघे में काल भैरवः गुलफोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतो रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् दाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सरमेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे देवी रहस्ये मृत्युञ्जय कवचं श्रीमहादेवार्पणमस्तु। भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरीं तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने अथ विनियोगः ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः सह कीलकं हौमीति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जय कवच पाठे विनियोगः ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे
ओम हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति त्रैलोचनोऽवताद्गण्डौ नासाम्ये त्रिपुरान्तकः मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंधरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वो मे मारशासनः शरवः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुलफोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ईशान्यामीश्वरः पायान् दाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सरमेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः हं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे देवी रहस्ये मृत्युञ्जय कवचं श्रीमहादेवार्पणमस्तु।